हासस्वातन्त्र्यम्। श्रीशाचार्यः प्रतिदिनं प्रातः एव कृषिकार्यादीनां परिशीलनार्थं क्षेत्रं गच्छति स्म। आदिनं तत्रैव तिष्ठति स्म च। तस्य सेवकस्य पुत्री शान्ता मध्याह्ने तस्मै भोजनं नयति स्म। सायङ्कालपर्यन्तं तत्रैव लघूनि कार्याणि कानिचित् कृत्वा यदा आचार्यः प्रतिप्रतिष्ठते तदा तम् अनुसरति स्म सा। श्रीशाचार्यः वृद्धः स्थूलकायश्च, अतः लघुकार्यस्य निमित्तम् अपि सः अन्यसाहाय्यम् अपेक्ष्यते स्म। शान्ता तस्य सर्वान् आदेशान् श्रद्धया पालयति स्म। एकदा भोजनानन्तरं श्रीशाचार्यः क्षेत्रस्य सीमाभागे सञ्चरन् अजारूकतावशात् आकाशाभिमुखं पतितः। क्षेत्रं तु पङ्कमयम् आसीत्, अतः तस्य समग्रं शरीरं पङ्के निमग्नम्। सः स्वस्य हस्तस्य साहाय्येन उत्थातुं प्रयत्नं कृतवान्, किन्तु तस्य प्रयत्नाः व्यर्थाः। शरीरस्थौल्यकारणतः सः उत्थातुं न शक्तः। शान्ता तस्य साहाय्यं कर्तुं प्रयासं कृतवती, किन्तु सा अपि असफला। श्रीशाचार्यः कष्टम् अनुभवन् एव अवदत्, समीपक्षेत्रे कार्यं कुर्वतः कर्मकरान् झटिति आह्वयतु इति। अनतिदूरे एव भूषणः कूपात् जलम् उद्धत्य क्षेत्रे वाहन् आसीत्। शान्ता यदा साहाय्यार्थं तम् आहूतवती तदा योग्यं जातम्। ह्यः सः मां विना कारणं तर्जितवान् आसीत्, अतः भगवता योग्यः दण्डः विहितः इति वदन् सः आगमनं निराकृतवान्। शान्ता खेदेन यदा प्रत्यागच्छन्ती आसीत् तदा शिवः नाम कर्मकरः मिलितः। शान्तातः प्रवृत्तं श्रुत्वा सः अपि साहाय्यं निराकुर्वन् अवदत्, सः लम्बोदरः पङ्के एव निमग्नः भवतु नाम। निर्धनानां कष्टं किञ्चिदपि न जानाति सः। भूमौ शयनात् कीदृशं सुखं प्राप्यते इति जानातु नाम सः इति। शान्ता असहाया जाता। अत्रान्तरे क्षेत्रं गच्छन्तौ नागः सोमश्च तया दृष्टौ। सा धावन्ती तयोः समीपं गत्वा श्रीशाचार्यस्य साहाय्यं करणीयम् इति प्रार्थितवती। श्रीशाचार्यः पङ्के पतितः अस्ति इति श्रुत्वा उच्चैः हसन् सोमः अवदत्, पङ्के पतित्वा कष्टम् अनुभवतः इतस्ततः लुठतः स्थूलकायस्य तस्य दर्शनं महते आनन्दाय स्यात्, भवती एव भाग्यशालिनी इति। किन्तु नागः श्रीशाचार्यस्य कष्टं श्रुत्वा आर्द्रहृदयः जातः। अन्येषां कष्टसमये हसनं क्रौर्यद्योतकम्, धिक् एतां प्रवृत्तिम् इति सोमं निन्दित्वा सः झटिति श्रीशाचार्यस्य साहाय्यार्थं निर्गतवान्। श्रीशाचार्यः इतोपि उत्थातुं प्रयतमानः एव आसीत्। नागः हस्तसाहाय्येन तम् उत्थाप्य अवदत्, आर्य, भवतः वयः अधिकम्, शक्तिः क्षीणा, अतः एकाकितया एवं क्षेत्रं प्रति आगमनं न क्षेमाय इति। अनन्तरं सः स्वस्य वृषभशकटेन श्रीशाचार्यं शान्तां च गृहं प्रापितवान्। पङ्कीर्णशरीरं पतिं दृष्ट्वा पत्नी आतङ्केन पृष्टवती, का एषा अवस्था भवतः इति। अनन्तरक्षणे एव तस्याः मुखतः हासः अपि निर्गतः पत्युः वेषस्य दर्शनात्। पादस्खलनात् पङ्के अपतम्। मम कष्टं दृष्ट्वा एषा 10 वर्षीया बालिका अपि आतङ्किता जाता, भवती तु हसति इति आक्षेपस्वरेण अवदत् श्रीशाचार्यः। एतत् श्रुत्वा पत्नी म्लानमुखा जाता।
शान्ता ततः निर्गत्य गृहस्य पृष्ठतः स्थितां श्रीशाचार्यष्णुषाम् अपृच्छत्, किम् अहं सकृत् सुभद्रां दृष्ट्वा आगच्छानि इति। सुभद्रा शान्तायाः सखी, सा अपि 10 वर्षीया एव। शान्ता इव सापि अन्यगृहे कार्यं करोति। किं कार्यं तत्र इति अपृच्छत् स्नुषा। श्रीशाचार्यः क्षेत्रे पतितवान् यत्तत् निवेदयितुम् इच्छामि इति अवदत् शान्ता। तदर्थं का त्वरा? कार्याणि अत्र राशीकृतानि सन्ति। सर्वाणि कार्याणि समाप्य गच्छतु इति आदिष्टवती स्नुषा। शान्ता निराशां प्राप्य कार्ये उद्युक्ता। यदा पात्रक्षालनं वस्त्रक्षालनं च समाप्तं तावता श्रीशाचार्यपत्नी आदिष्टवती यत् शुष्कनारिकेलानि काकेभ्यः रक्षताम् इति। विरोधं कर्तुम् अशक्नुवती शान्ता अङ्कणे उपविश्य काकनिवारणे अवधानं दत्तवती। अत्रान्तरे कस्यचित् कार्यस्य निमित्तं तस्याः पिता भीमः तत्र आगतवान्। पितरं दृष्ट्वा सा सन्तोषेण उक्तवती, तात, सुभद्रां दृष्ट्वा अचिरात् एव प्रत्यागमिष्यामि इति। भीमः अनुमतिं दत्तवान्। ते उभे अपि कीदृशं वार्तालापं करिष्यतः इति ज्ञातुम् इच्छन् सः रहसि पुत्रीम् अनुसृतवान्। सुभद्रा गोष्ठे धेनुभ्यः तृणं यच्छन्ती आसीत्। यदा शान्ता धावन्ती तस्याः समीपम् आगता तदा सा क्रियमाणं कार्यं परित्यज्य अपृच्छत्, कः विशेषः शान्ते इति। अद्य क्षेत्रे किं जातम् इति किं ज्ञायते? अस्माकम् आचार्यः आकाशाभिमुखं पतितवान् पङ्के। हस्तौ पादौ च चालयन् सः शिशुः इव करोति स्म। पङ्कमयं तं दृष्ट्वत्याह मया तु हासः प्राप्तः इति हसन्ती उक्तवती शान्ता। सुभद्रापि हसन्ती अपृच्छत्, सः कथं पतितः इति। एवम् इति वदन्ती आचार्यस्य पतनम् अभिनीय दर्शितवती शान्ता। आचार्यः यदा पतितः तदा वस्तुतः हासः आगतः, तथापि अहं न हसितवती। तदा हासः अनुचितः खलु? किमपि वक्तुं हसितुं वा अस्माकं पूर्णस्वातन्त्र्यं नास्ति खलु? अतः भवत्याः समीपम् आगत्य सर्वं निवेद्य हसनीयम् इति मम इच्छा आसीत्। किन्तु गृहे एकैकं कार्यम् अवदत्। यावत् भवतीम् उक्त्वा न हसामि तावत् मम न निश्चिन्तता इत्यतः अहम् इदानीम् अत्र आगता इति अवदत् शान्ता। इदानीम् आतृप्ति हसतु तावत् इति सुभद्रा उक्तवती। ततः उभे अपि पुनः हसितवत्यौ। एतत् सर्वं दृष्ट्वा गृहं प्रति गतः भीमः स्वपत्नीम् अवदत्, वयम् अस्मदीयानाम् अपत्यानां स्वातन्त्र्यं बाल्ये एव अपहरन्तः स्मः। श्वः आरभ्य शान्ता श्रीशाचार्यस्य गृहं प्रति न, अपि तु विद्यालयं प्रति गच्छतु। तत्र सा हासक्रीडनाध्ययनादि स्वातन्त्र्यस्य सुखं पूर्णतः अनुभवतु। तत् स्वातन्त्र्यं प्राप्तुं तस्याः अस्ति जन्मसिद्धः अधिकारः इति। कथा समाप्ता।